श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। ఓం నమో వెంకటేశాయ. అఖిలాండకోటి బ్రహ్మాండ నాయకుడైనటువంటి శ్రీ వెంకటేశ్వర స్వామి వారి సన్నిధిలో లోక కళ్యాణార్థం తిరుమల తిరుపతి దేవస్థానం వారు ప్రతినిత్యం అఖండ వేద పారాయణం అనేటువంటి కార్యక్రమాన్ని నిర్వహిస్తూ ఉన్నారు. ఈ కార్యక్రమంలో భాగంగా ఋగ్వేద పారాయణం జరుగుతూ ఉన్నది. ఋగ్వేదములో చెప్పబడిన గాయత్ర్యాది ఛందస్సులలో 7వది అయిన జగతీ ఛందస్సు యొక్క స్వరూపము ఈ విధముగా ఉన్నది. 48 అక్షరములుగాను 4 పాదములుగాను పాదమునకు 12 అక్షరములుగాను ఉన్నది. ఈ జగతీ ఛందస్సు విశ్వే దేవతల నుంచి ప్రకాశించినట్లు శృతివాక్యములు తెలియజేస్తూ ఉన్నాయి. జగతీ ఛందస్కములైన మంత్రములు పఠనం ద్వారా, శ్రవణం ద్వారా, అనుష్ఠానం ద్వారా పశు సంపద కలుగుతాయి అని జగత్యౌ పశుకామః కుర్వీత జాగతా వై పశవః పశుమాన్ భవతి ఇత్యాది వేదవాక్యములు తెలియజేస్తూ ఉన్నాయి. ఋగ్వేదములో 1358 జగతీ ఛందస్కములైన మంత్రములు ఉన్నాయి. ఇటువంటి ఛందస్సులతో కూడిన ఈ ఋగ్వేద పారాయణం అనంత భక్త కోటి సమూహమునకు అత్యంత ఫలదాయకం కావాలి అని స్వామివారిని ప్రార్థిస్తూ నేటి పారాయణం ప్రారంభిస్తున్నాం. ఓం వైశ్వానరాయేతి పంచదశస్య సూక్తస్య గాథినో విశ్వామిత్రః వైశ్వానరోగ్నిర్జగతి వైశ్వానరాయాధిషణామృతావృధే ఘృతన్న భూతమగ్నయే జనామసి ద్వితాహోతారం మనోషశ్చ వాఘతో ధియారథన్న కురీషः సమృణ్వతి సరోచయజ్జనుషారోదాసి ఉభే సమాత్రోరాభవత్పుత్ర ఈడ్యాః హవ్యవాలగ్నిరజరశ్చ నోహితో దూళభో విషామతీతిర్విభావాసుః క్రత్వా దక్షస్య తరుషో విధర్మణి దేవాసో అగ్నిం జానయంత చిత్తీభిః రుచానం భానురాజ్యోతిషా మహామత్యన్నవాజం సనిష్యన్నుపబ్రువే ఆమంద్రస్య సనిష్యంతో వరేణ్యం వృణీమహే అహ్రాయం వాజామృగ్మియం రాతిం భృగోనాముషిజం కవిక్రాతుమగ్నిం రాజన్తం దివ్యేన శోచిషా అగ్నిం సుమ్నాయాదధిరే పురోజనా వాజశ్రవసమిహ వృక్తబర్హిషః యదస్రోచః సురుచం విశ్వదేవ్యం రుద్రం యజ్ఞానాం సాధాదిష్టిమపసా పావాకశోచేతవహి క్షయం పరిహోతర్యజ్ఞేషు వృక్తబర్హిషో నరాః అగ్నే దువా ఇచ్ఛమానాస ఆప్యముపాసతే ద్రవీణం దేహితేభ్యః ఆరోదాసి అపృణదాస్వర్మహద్ధారయతే నమపసో అధారయన్ సో అధ్వరాయ పరీణీయతే కవిరత్యో న వాజా సాతయే చ నోహితః నమస్యత హవ్యరాతిం స్వధ్వరందో వస్య తదమ్యం జాతవేదసం రథీర్హృతస్య బృహతో విచర్షనిరగ్నిర్దేవానామభవత్ పురోహితః
तिस्रो यह्वस्या समिधः परिज्मनोऽग्नेरापुनन्नुषिजो अमृत्यवः तासामेकामदाधुर्मत्ये भुजामुलोकमुद्वे उपाजामिमीयतुः विशाम् कविम् विष्पतिम् मानुषीरिषः संसीम कृण्वन् स्वधीतिम् न तेजासे स उद्वतो निवतो याति वेवीषत्स गर्भामेषु भुवानेषु दीधरत् स जिन्वते जठरेषु प्रजग्निवान् वृषा चित्रेषु नानादन्न सिंहः वैश्वानरः पृथुपाजा अमर्त्यो वसुरत्नादयामानो विदाशुषे वैश्वानरः प्रत्नथानाकमारोहद्दिवस्पृष्ठम् वन्दामानः सुमन्माभिः स पूर्ववज्जनयन् जन्तवेधनम् समानमज्मम् पर्येति जागृभिः ऋतावानयज्ञयम् विप्रामुक्त्या अमायम् दधेमातरिष्वादिवीक्षयम् तञ्चित्रयामम् हरिकेशमीमहे सुदीतिमग्निम् सोविताय नव्यासे शुचिन्नयामन्निशिरम् स्वदृशम् केतुम् दिवो रोचनस्थामूषर्बुधम् अग्निम् मूर्धानम् दिवो अप्रातिष्कृतम् तमीमहे नमसा वाजिनम् बृहत् मन्द्रम् होतारम् शुचिमद्वायाविनम् दमो न समुक्थ्यम् विश्वदर्शनिम् रथन्न चित्रम् वपूषाय दर्शतम् अनुर्हितम् सदमित्राय ईमहे वैश्वानरायेत्येकादशर्चस्य सूक्तस्य गाथिरो विश्वामित्रः वैश्वानरोऽग्निर्जगति वैश्वानराय पृथुपाजासे विभो रत्ना विधन्तधरुणेषु गातावे अग्निर्हि देवाम् अमृतो दुवस्यत्यथा धर्माणि सनता न दूदुषत् अन्तर्दूतो रोदसी तस्म ईयते होता निषत्तो मनोषः पुरोहितः क्षयम् बृहन्तम् परिभूषदिद्युभिर्देवेभिरग्निरीशितो धिया वासुः केतयज्ञानाम् विदधस्य साधानम् विप्रासो अग्निम् माहयन्त चित्तीभिः अपांसि यस्मिन्नधिसन्ददुर्गिरस्तस्मिन् सुम्नानि यजामान आचाके पिता यज्ञानामसूरो विपश्चिताम् विमानामग्निर्वयुनम् च वाघता आविवेश रोदासी भूरि वर्पसा पुरुप्रियो भन्दते धामाभिः कविः चन्द्रमग्निम् चन्द्रराथम् हरिव्रतम् वैश्वानरमप्सुषदम् स्वर्विदम् विगाहन्तोर्निन्तवीषीभिरावृतम् भूर्निम् देवास इह शुश्रियम् ददुः
अग्निर्देवेभिर्मनुषश्च जन्तुभिस्तन्वानो यज्ञम् पूरुपेशा सन्धिया रथिरन्तरीयते सादादिष्टिभिर्जीरोदमूना अभिषस्ति चातानः अग्नेजरस्वस्वपत्य आयुन्योर्जापिन्वस्वसमिषो दिदीहिनः वयांसि जिन्व बृहतश्चाजागृव उषिग्देवानामसि सुक्रतुर्विपा विश्वतीयह्वमतिथिन्नरः सदा यन्तारन्धीनामुषिजम् च बाधताम् अध्वराणाम् चेतानम् जातवेदसम् प्रशंसन्ति नमासा ज्योतिभिर्वृधे विभावा देवः सुरणः परीक्षितिरग्निर्बाभूवशवासा सुमद्राथः तस्य व्रतानि भूरि पोषिणो वयमुपाभूषे मदम आसु वृत्तिभिः वैश्वानरतवधामान्या चाके येभिः स्वर्विदभावो विचक्षणा जात आपृणो भुवना निरोदासी अग्नेता विश्वा परिभूरासित्मना वैश्वानरस्य दंसनाभ्यो बृहदरीनादेकस्वपस्यया कविः उभापितरा महयन्न जायताग्निर्द्या वा पृथिवी भूरिरेतसा समित्समिदित्येकादशर्चस्य सूक्तस्य गाथिनो विश्वामित्रः यद्भस्तनो नपार इलो बर्हिः देवीर्त्वार उषासा नक्ता दैव्यो होतारौ प्रचेतसौ तिस्रो देव्यः सरस्वतीला भारत्यः त्वष्टा वनस्पतिः स्वाहा कृतय इति क्रमेण देवतास्त्रिष्टुप् समित्सामित्सुमना बोध्यस्मे शुचा सुमतिम् राशिव स्वाहा आदेव देवान् यजथाय वक्षि सखा सखीन् सुमना यक्ष्यग्ने यन्देवासस्त्रिरहन्नायजन्ते दिवे दिवे वरुणो मित्रो अग्निः सेमै यज्ञम् मधुमन्तम् गृधीनस्तनो नपाद्घृतयो निम्विधन्तम् प्रदीधीतिर्विश्ववाराजिगाति होतारमिळः प्राथमै यजध्यै अच्छानमोभिर्वृषभम् वन्दध्यै स देवान्यक्षदिशतो यजीयान् ऊर्ध्वो वाङ्गातुरध्वरे आकार्योर्ध्वा शोषींषि प्रस्थितारजांसि दिवो वानाभान्यासादिहोतास्तृणीमहि देवव्याचा विबर्हिः सप्तहोत्राणि मनसा वृणाना इन्वन्तो विश्वम् प्रतीयन्नृतेन नृपेशासो विदथेषु प्रजाता अभी
इमै यज्ञम् विचारन्त पूर्वीः आभन्दामाने उषसा उपागे उतस्मायेते तन्वा आविरूपे यथा नो मित्रो वरुणो जुजोषदिन्द्रो मरुत्वाम् उत वामहोभिः दैव्या होतारा प्रथमान्युञ्जे सप्तपृक्षासस्वधया मदन्ति ऋतम् शंसन्त ऋतमित्त आहुरनुव्रतम् व्रतपादीध्यानाः आभारती भारतीभिः सजोषा इळा देवैर्मनुष्येभिरग्निः सरस्वती सारस्वतेभिरर्वाक्तिः स देवीर्बर्हिरेदम् सादन्तु तन्नस्तुरीपमधा पोषयित्नु देवस्त्वष्टर्विराडाणस्य श्व यतो वीरः कर्मण्यः सुदक्षो युक्तग्रावजायते देवकामः वनस्पते वा सृजोपदेवानग्निर्हविष्यामिता सूदयाति सेदुहोता सत्यतारो यजाति यथा देवानाञ्जनीमानि वेद आयाह्यग्ने समिधानो अर्वा इन्द्रेण देवैः सरथम् तुरेभिः बर्हिर्न आस्तामदीतिः सुपुत्रा स्वाहा देवा अमृतामादयन्ताम् प्रत्यग्निरित्येकादशर्चस्य सूक्तस्य गाथिनो विश्वामित्रः अग्निस्त्रिष्टप प्रत्यग्निरुषसश्चेकीतानो बोधिविप्रः पदवीः कवीनाम् पृथुराजा देवयद्भिः समिद्धोपद्वारातमासो वह्निरावः प्रेत्वग्निर्वा वृधे स्तोमेभिर्दीर्भिस्तोतॄणान्नामस्य उक्थैः पूर्वीररतस्य सन्दृशश्च कानः सन्दूतो अद्यौ दुषसो विलोके अधायज्ञर्मानुषीषु विक्ष्वा अपाङ्गर्भो मित्रऋतेन साधन् आहर्यतो याजतः सान्वस्थातभूद्विप्रो हव्यो मतीनाम् मित्रो अग्निर्भावति यत्समिद्धो मित्रो होता वरुणो जातवेदाः मित्रो अध्वर्युरीशिरोदमो न मित्रः सिन्धो नमुत पर्वतानाम् पाति प्रियम् रिपो अग्रम् पदम् वेः पाति यः पश्चरणम् सूर्यस्य पातिनाभा सप्तशीर्षाणमग्निः पाति देवानामुपमादामृश्वः ऋभुश्चक्र ईद्यम् चारुनामविश्वानि देवो वयुनानि विद्वान् ससस्य चर्म घृतवत्पदम् वेस्तदिदग्निरक्षत्य प्रायुच्छन्
आयोनिमग्निर्घृतवन्तमस्थात् पृथुप्रागाणमुषन्तामुषानः दीद्यानः शुचिर्विश्वः पावकः पुनः पुनर्मातरा नव्यासीकः सद्यो जात ओषधीभिर्ववक्षे यदि वर्धन्ति प्रस्वो घृतेन आपा इव प्रवता शुम्भमाना उरुष्यदग्निः पित्रोरुपस्थे उरुष्टुतः समिधा यः वो अद्योद्वर्ष्मन् दिवो अधिनाभा पृथिव्याः मित्रो अग्निरीड्यो मातरिश्वादूतो वक्षद्यजथाय देवान् उरस्तम्भीत् समिधानाकामृश्वो निर्भवन्नुत्तमो रोचनाना यदि मृगभ्यः परिमातरिष्वा गुहासन्तम् हव्यवाहम् समीधे इलामग्ने पुरुदंसम् सनिङ्गो शश्वत्तमम् हवामानाय साधा स्यान्नः सोनस्तनायो विजावाग्ने साते सुमतिर्भूत्वस्मे प्रकारव इत्येकादशर्चस्य सूक्तस्य गाथिनो विश्वामित्रः अग्निस्त्रिष्टप प्रकारवो मनना वच्यमाना देवद्रीचीन्नयत देवयन्ताः दक्षिणावाग्वाजिनी प्राच्येति हविर्भरन्त्यग्नये घृताची आरोदासी अपृणा जायामान उत प्ररिक्था अधनुप्रायज्यो दिवश्चीदग्ने महिना पृथिव्या वक्ष्यन्तान् देवह्नायः सप्तजिह्वाः द्योश्चत्वा पृथिवी यज्ञियासो निहोतारम् सादयन्ते दमाय यदि विशो मानुषीर्देवयन्तीः प्रयस्वती लीलाते शुक्रमर्चिः महान् सधस्थे ध्रुव आनिषत्तोऽन्तर्द्याव माहीने हर्यामाणः आस्क्रे सपत्नी अजरे अमृक्ते सपर्दुघे उरुगायस्याधेनु व्रतादे अग्ने महतो महानितवक्रत्वा रोदासी आतातन्था त्वन्दूतो आभवो जायामानस्त्वन्नेता वृषभदर्शनीनाम् ऋतस्या वा केशिना योग्याभिर्घृतस्नुवा रोहिता धुरिधिष्वा अथावाह देवान् देवविश्वान् स्वध्वरा गृह्णहि जातवेदः दिवश्चिदाते रुचयन्त लोका उषो विभातिरनुभासि पूर्वीः अपो यदग्न उषधग्वनेषु होतुर्मन्मन्त्रस्यापनयन्त देवाः उरौ वाये अन्तरिक्षे मदन्ति दिवो वाये रोचने सन्ति देवाः
उमा वाये सुहवासो यजत्रा आये मिरे रथ्यो अग्ने अश्वाः ऐभिरग्ने सरथैया रथं वा विभवो ह्यश्वाः पत्नीवतस्त्रिंशदन्त्रींश्च देवानानुष्वधमावाहमादयस्व सहोदायस्य रोदासीचिदुर्वी यज्ञै यज्ञमभिवृधे गृणीतः प्राची अध्वरे वातस्थतुः सुमेके ऋतावारी ऋतजातस्य सत्ये इळामग्ने पुरुदंसम् सनिङ्गो शश्वत्तमम् हवामानाय साधा स्यान्नः सोनस्तनायो विजावाग्ने साते सुमतिर्भूत्वस्मे प्रय आरुरित्येकादशर्चस्य सूक्तस्य गाधिनो विश्वामित्रः अग्निस्तृष्टुप् प्रय आरुष्येति पृष्ठस्य धासेरा मातरा विविशुः सप्तवाणीः परीक्षिता पितरा सञ्चारेते प्रसस्राते दीर्घमायुः प्रयक्षे दिवक्षासो धेनवो वृष्णो अश्वा देवीरातस्थौ मधुमद्वहन्ति ऋतस्य त्वा सदा शिक्षेमयन्तम् पर्येकाचरति वर्तनिङ्गौः आसीमरोहत्सु यमा भवन्तीः परिश्चिकित्वान् राजविद्रायीणाम् प्रनीलापृष्ठो अतसस्याधासे स्था आवासयत्पुरुधः प्रातीकः महित्वाष्टमूर्जयन्तीरजुर्यम् स्था भूयमानम् वहतो वहन्ति व्यङ्गेभिर्विद्युतानः सधस्थ एकामिव रोदासी आविवेश जानन्ति वृष्णो अरुषस्य शेवामुत ब्रद्धस्य शासाने रणन्ति दिवो रुचः सुरुचो रोचमाना इडायेषाङ्गन्या माहि नागीः उत पितृभ्याम् प्रविदानुघोषम् महो महद्भ्यामनयन्त शोषम् उक्षाह यत्र परिधानमक्तोरनुस्वन्धामजरितुर्ववक्षा अध्वर्यभिः पञ्चभिः सप्त विप्राः प्रियम् रक्षन्ते निहितम् पदम् वेः प्राञ्चो मदन्त्युक्षणो अजुर्या देवा देवानामनुः व्रतागुः दैव्याहोतारा प्रथमान्युञ्जे सप्तपृक्षासस्वधया मदन्ति ऋतम् शंसन्त ऋतमित्त आहुरनुव्रतम् व्रतपादीध्यानाः वृषायन्ते महे अद्याय पूर्वीर्वृष्णे चित्राय रश्मयः सुयामाः देवाहोतर्मन्त्रतारश्चिकित्वान् महो देवान् रोदासी येह वक्षी
वृक्षप्रायजो द्रविणः सुवाचः सुकेतव उषसो देवदूषुः उतोचीदग्ने महिना पृथिव्याः कृतञ्चिदेन सम्महेदाशस्य इलामग्ने पुरुदंसं सनिङ्गो शश्वत्तमम् हवामानाय साधा स्यान्नः सूनुस्तनायो विजावाग्ने साते सुमतिर्भूत्वस्मे अञ्जन्तीत्येकादशर्चस्य सूक्तस्य गाथिनो विश्वामित्रो यूपः षष्ठ्यादिपञ्चानां यूपाः अन्त्यायां व्रश्चनस्त्रिष्टिप् तृतीया सप्तम्यावनुष्टुभौ अञ्जन्ति त्वामध्वरे देवयन्तो वनस्पते मधुना दैव्येन यदूर्ध्वस्तिष्ठाद्रवीणेह धत्ताद्यद्वाक्षयो मातुरस्य उपस्थे समिद्धस्य श्रयामाणः पुरस्ताद् ब्रह्मावन्वानो अजरम् सुवीरम् आरे अस्मदमातिम् बाधामान उच्छ्रायस्व महते सौभागाय उच्छ्रायस्व वनस्पते वर्ष्मन् पृथिव्या अधि सुमीतिमीयमानो वर्चोधायज्ञवाहसे युवा सुवासाः परिवीत आगात्सवश्रेयान् भवति जायमानः तन्धीरासः कवय उन्नायन्ति स्वाध्यो मनसा देवयन्ताः जातो जायते सुदिनत्वे अह्नां समर्य आविदथे वर्धमानः पुनन्ति धीरा अपसो मनीषा देवया विप्र उदीयत्ति वाचम् यान्वो नरो देवयन्तो निमिम्युर्वनस्पते स्वधीतिर्वा तदक्ष ते देवासस्वरावस्थस्थिवांसः प्रजावादस्मे दीधिषन्तु रत्नम् ये वृक्नासो अधिक्षमिनिमीतासो यतश्रोचः तेनो व्यन्तु वार्यम् देवत्राक्षे प्रसादासः आदित्या रुद्रावसावः सुनीथाद्या वाक्षामा पृथिवी अन्तरिक्षम् सजोषासो यज्ञमावन्तु देवा ऊर्ध्वम् गृह्ण्वन्त्वध्वरस्य केतुम् हंसा इव श्रेणिशो यतानाः शुक्रावसानाः सरावो न आगुः नीयमानाः कविभिः पुरस्ताद् देवा देवानामपीयन्ति पाथाः शृङ्गानीवेच्छृङ्गिणाम् सन्दादृश्रे च शालावन्तः स्वरावः पृथिव्याम् वाघद्भिर्वा विहवे श्रोषामाणा अस्मान् आवन्तु पृतनाज्येषु वनस्पते शतवल्शो विरोहसहस्रावल्शाविवयम् रोहेम
यन्त्वामयं स्वधीतिस्तेजामानः प्रणिनाय महते सौभागाय सखाय इति न वर्चस्य सूक्तस्य गाथिनो विश्वामित्रः अग्निर्बृहति अन्त्यात्रिष्टुप् सखायस्त्वावमहे देवं मर्तास ऊतये अपान्नपातं सुभगं सुदीदीतिं सुप्रदोर्तिमनेहसम् कायमानो वनात्वय्यन्मातृरजागन्नपः न दत्ते अग्ने प्रमृषे निवर्तारय्यद्दूरे सन्निहा भावः अतिदृष्टं वा वक्षिथाथैव सुमना असि प्रप्राण्येयन्ति पर्यन्य आसते येषां सख्ये असि श्रितः ईवां समतिश्रितः शश्वतीरतीशश्चताः अन्वीमविन्दन्निचिरासो अद्रुहोऽप्सु सिंहमिव श्रितम् ससृवां सामिवत्मनाग्निमित्थातिरोहितम् ऐनन्नयन्मातरिष्वा परावतो देवेभ्यो मथितं परि तन्त्वामर्ता अगृभ्रत देवेभ्यो हव्यवाहन विश्वान्यद्यज्ञाम् आभिपासीमानुषतवक्रत्वाय विष्ठ्या तद्भद्रन्तवादं सनापाकाय चिच्छदयति त्वाय्यरग्ने पशवः समासाते समिद्धमपि शर्वरे आजुहोता स्वद्धरं क्षीरं पावकशोषिषम् आशन्दोतमाजिरं रत्नमीड्यं सृष्टिदेवं सपर्यता त्रीणीशतात्रिसहस्राण्यग्निं त्रिंशच्च देवानवाचा सपर्यन् औक्षन् घृतैरस्तृणन् बर्हिरस्मा आदिद्धोतारण्यासादयन्ता त्वामग्न इति न वर्चस्य सूक्तस्य गाथिनो विश्वामित्रः अग्निरुष्णिक त्वामग्ने मनीषिणः सम्राजन् चर्षणीनाम् देवं मर्तास इन्धते समध्वरे त्वायज्ञेष्वृत्विजमग्ने होतारमीलते गोपारतस्यादीदिः स्वेदमे सखायस्ते ददाशति समिधा जातवेदसे सो अग्ने धत्ते सुवीर्यं सपुष्यति स केतुरध्वराणामग्निर्देवेभिरागामत् अञ्जानः सप्तहोतृभिर्हविष्माते प्रहोत्रे पूर्व्यं वचोऽग्नये भरता बृहत् विपाञ्ज्योतींषि बिभ्रातेन वेधसे अग्निं वर्धन्तु नो गिरो यतो जायात उक्थ्याः महे वाजायद्रवीणाय दर्शतः अग्नेयजिष्ठो अध्वरे देवान् देवयते याज होता
तिसृधाः स नः पावकदीदिः द्युमदस्मे सुवीर्यम् भवास्तोतृभ्यो अन्तामस्वस्तये तन्त्वा विप्रा विपन्यवो जागृवांसः समिन्धरे हव्यवाहममत्यम् सहोवृधम् अग्निर्होतेति न वर्चस्य सूक्तस्य गाथिनो विश्वामित्रः अग्निर्गायत्री अग्निर्होता पुरोहितोद्धरस्य विचर्षणिः स वेदयज्ञमानृषक् सहोव्यवादमर्त्य उषिग्दूतश्च नोहितः अग्निर्धिया समृण्वति अग्निर्धिया सचेदति केतुर्यज्ञस्य पूर्व्यः अर्थम् ह्यस्य तरणि अग्निम् सूनुम् सनश्रुतम् सहसो जातवेदसम् वह्निम् देवा आकृण्वत अदाभ्यः पुर एताविषामग्निर्मानुषीणाम् तूर्णीरथः स दानवाः साह्वान् विश्वा अभियुजः क्रतुर्देवानाममृक्तः अग्निस्तु विश्रावस्तमः अभिप्रयांसि वाः साधाश्वा अश्नोति मर्त्याः क्षयम् पावकशोचिषः परिविश्वानि सुधीताग्नेरश्याममन्माभिः विप्रासो जातवेदसः अग्ने विश्वानि वार्या वाजेषु सनिशामहे द्वे देवास एरीरे इन्द्राग्नी इति न वर्चस्य सूक्तस्य गाथिनो विश्वामित्रः इन्द्राग्नी गायत्री इन्द्राग्नी आगातम् सुतङ्गीर्भिर्नभो वरेण्यम् अस्य पादन्धियेषिता इन्द्राग्नी जरितुः सचा यज्ञो जीगाति चेतानः अयापादमिमम् सुतम् इन्द्रामग्निम् काविच्छदा यज्ञस्य ज्योत्या वृणे ता सोमस्येह तृम्बता तोषावृत्रहणाहुवे सजित्वा नापाराजिता इन्द्राग्नी वाजसातामा प्रवामर्चन्त्युत्थिनो नीथाविदो जरिताराः इन्द्राग्नी इष आवृणे इन्द्राग्नी नवतिम् पुरो दासपत्नीरधोनुतम् साकमेकेन कर्मणा इन्द्राग्नी अपासस्पर्युपप्रयन्ति धीतयाः ऋतस्यापथ्या अनु इन्द्राग्नीतविषाणीवाम् सधस्थानि प्रयांसि च युवोरप्तोर्यम् हितम् इन्द्राग्नीरोचना दिवः परिवाजेषु भूषथः तद्वाञ्चेति
प्रवीर्यम् शान्ता पृथिवी शिवमन्तरिक्षम् द्यौर्नो देव्यभायन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ